प्रियछात्राः भवतां पुनः स्वागतम्। अत्र निरुक्तस्य सप्तमाध्याये ये विचाराः प्रस्तुताः तद्विषये किञ्चित् परिशीलयामः। आदौ तावत् निरुक्तस्य सप्तमे अध्याये देवतानाम् आकारचिन्तनम् इति विषये किञ्चित् चर्चां कुर्मः। निरुक्तस्य सप्तमे अध्याये देवतानाम् आकारविषयकविचाराः वर्तन्ते। अथ आकारचिन्तनं देवतानाम् इति आरभ्यते। देवतानाम् आकारविषयकचर्चा। देवतानाम् आकृतिविचाराः इतः परं क्रियते। अथ नाम इतः परं देवतानाम् आकारचिन्तनम् आकृतिविचाराः क्रियन्ते इति। सप्तमाध्याये इतः पूर्वं ऋचां त्रैविध्यं प्रतिपादितं। प्रत्यक्षकृताः, परोक्षकृताः, आध्यात्मिक्यश्च इत्यादिरूपेण त्रैविध्यं ऋचां प्रतिपादितम्। अनादिष्टदेवता मन्त्रविचारः अपि तत्र कृतः वर्तते। मन्त्रे यदि देवता लिङ्गं न दृश्यते तर्हि तत्र कथं विचारणीयम् इति विषये अपि इतः पूर्वं प्रस्तुतम् आसीत्। आगच्छन्तु देवतानाम् आकारचिन्तने किं किम् उक्तं महर्षिणा यास्केन इति पश्यामः। अत्र मतचतुष्टयं वर्तते। तत्र प्रथमं मतम् उपस्थापयति। पुरुषविधा स्युः इत्येकम्। अर्थात् देवताः किमाकारकाः इति चिन्तने प्रथमं मतम् उपन्यस्तं। पुरुषाकृतिः मनुष्याणामिव देवतानाम् आकृतिः स्युः, आकृतिः भवन्ति इति उच्यते। तत्र को हेतुः इति चेत् उच्यते यतोहि चेतनावद्वद्धि स्तुतयो भवन्ति। यतोहि चेतनवत् मनुष्याः यथा सचेताः भवन्ति तद्वत् स्तुतयः मन्त्रे दृश्यते। अतः ते पुरुषविधाः इति। अथ च तथाभिधानानि इति उच्यते। अर्थात् तथाभिधानानि यतोहि अभिधानानि परस्परम् अभिधानम् उत्तरप्रत्युत्तरादिकम् अपि मन्त्रे सम्बोधनाधिरूपेण दृश्यते। अतः इत्यपि अपरः हेतुः। पुनः अथापि पौरुषविधिकैरङ्गैः संस्तूयन्ते। पौरुषविधिकैः अङ्गैः अथापि अन्यदपि कारणं वर्तते। पौरुषविधिकैः अङ्गैः संस्तूयन्ते इति। मनुष्यवद् देवतानाम् अङ्गवर्णनपरास्तुतयः वर्तन्ते इति। कथम् इत्युक्ते ऋग्वेदे वर्तते ऋष्वात इन्द्रस्थविरस्य बाहू इति। अत्र शत्रूणां नाशकः, शत्रूणां नाशकरूपौ बाहू इन्द्रस्य वर्तते इति दृश्यते किल, अतः तथा उक्तम्। पुनरुच्यते अथापि पौरुषविधिकैर्द्रव्यसंयोगैः। पौरुषविधिकैः द्रव्यसंयोगैः अर्थात् मनुष्यसम्बन्धी द्रव्यैः देवतानां स्तुतयः कृताः वर्तन्ते इति। तत् कथमिति चेत् आद्वाभ्यां हरिभ्यामिन्द्रयाहि इत्यादि मन्त्रे अस्माभिः द्रष्टुं शक्यते। द्वाभ्यां हरिभ्याम् अश्वद्वयेन आयाहि इति उच्यते। अतः तथा पुरुषविधा स्युः। अथापि अन्यदपि उच्यते अथापि पौरुषविधिकैः कर्मभिः इति। मनुष्यैरिव भक्षणादिकर्मणा सह स्तूयन्ते इत्यपि अपरः हेतुः उच्यते। पौरुषविधिकैः कर्मभिः अद्धीन्द्रपिबच प्रस्थितस्य इत्यादि मन्त्रे द्रष्टुं शक्यते। भोजन पानादि सोमरसपानादि पुरोडाशभक्षणादि कर्मणा सह तेषां स्तुतिः वर्तते इति। अतः पुरुषविधा स्युः इति एकं मतम्। द्वितीयं मतं पश्यामः। तत्र इत्थं निगदितं वर्तते। द्वितीयं मतम् उपस्थापयति महर्षिः। अपुरुषविधा स्युः इत्यपरम्। अपुरुषाकृतिः अमानुष्य आकृतिः देवतानां प्रथमं पुरुषविधाः इति उक्तम्। इदानीं द्वितीये मते वदति अपुरुषविधा स्युः इति। अपुरुषविधाः नाम
देवतानाम् आकृतिः मनुष्यसदृशाः नैव भवन्ति इति द्वितीयं मतं। तत्र हेतुप्रदर्शनं पश्यन्तु। अपि तु यद्दृश्यते अपुरुषविधं तत् यथा अग्निर्वायुरादित्यः पृथिवी चन्द्रमा इति यदाकारकम् अस्माभिः प्रत्यक्षरूपेण दृश्यते तत्तु अपुरुषमेव खलु इति उच्यते। यथा अग्नि सूर्य पृथिवी एतेषां देवानाम् आकृतयः पुरुषाकृतेः भिन्नः वर्तते एव, अतः अपुरुषाकृतयः ते इति वदन्ति। अथ च यथो एतच्चेतनावद्वद्धि स्तुतयो भवन्ति इत्यचेतनान्यप्येवं स्तूयन्ते यथा अक्षप्रभृतीन्योषधिपर्यन्तानि इति। पूर्वं हेतुप्रदर्शनं प्रथमे मते उक्तं यत् चेतनवत् स्तुतिः क्रियते इति। तत्तु अक्षप्रभृति ओषधिपर्यन्त अचेतने अपि दृश्यन्ते इति उच्यते। अतः पुनश्च मतम् इमं पुष्टीकर्तुम् अपरं कारणं वदति। यथो एतत् पौरुषविधिकैर्द्रव्यसंयोगैरित्येतदपि तादृशमेव। द्रव्यसंयोगैः इति यदुक्तं पूर्वं तदपि अचेतने अपि तत्तु दृश्यते एव इति वदति। यथा अश्वगृहादिद्रव्यैः सह संस्तूयन्ते इति पूर्वं यदुक्तं तत्तु अचेतने अपि अस्ति इति। अभिक्रन्दति हरितेभिरासभिः इति ग्राव्णः स्तुतयः वर्तते इत्येतादृशकारणानि उच्यन्ते। पुनश्च यथो एतत् पौरुषविधिकैः कर्मभिरित्येतदपि तादृशमेव। भक्षणपाणादिकर्मणा सह स्तूयन्ते देवताः इति पूर्वम् उक्तं तत्तु अचेतनेऽपि वर्ण्यते इति उच्यते। कथम् इति चेत् होतुश्चित् पूर्वे हविरद्यमाशत इति ऋग्वेदस्य मन्त्रे अद्यं हविः अर्थात् शिलाखण्डाः हविः अद्यम् आशत्। शिलाखण्डाः भक्ष्यं हविं भक्षणं कृतवन्तः इत्यादि शिलाखण्डानां भक्षणपरा या ऋचः वर्तन्ते तत्तु प्राप्यते एव। अतः अपुरुषविधाः स्युः इति द्वितीयं मतम् उपन्यस्तम्। अथ तृतीयं मतं पश्यामः। तृतीये मते उच्यते अपि वा उभयविधाः स्युः उभयविधौ प्रमाणस्य सद्भावात्। अर्थात् अपि वा अथवा उभयविधाः स्युः द्विधा अपि देवतानाम् आकाराः भवन्ति इति उच्यते। यतो हि द्विधा सत्वस्य प्रमाणस्य उपलभ्यमानत्वात्। चेतनाचेतनरूपेण उभयाकाराः देवताः इति तृतीयं मतम्। अथ अन्तिमं चतुर्थं मतम् उपस्थापयति। अपि वा पुरुषविधानामेव सतां कर्मात्मान एते स्युः यथा यज्ञो यजमानस्य इति। अत्र सम्यक् अवधेयं भवद्भिः किमुच्यते इति। अपि वा चेतनाचेतनत्वेन उभयाकारकाः सन्ति देवताः। तेषु अचेतनरूपाणि तु कर्मात्मानः स्युः, यानि च चेतनप्रकृतिदेवताधीनाः भवन्ति। तात्पर्यमिदं वर्तते यत् उभयविधाः अपि देवताः भवन्ति, पुरुषविधाः अपुरुषविधाश्च। तत्र पुरुषविधाः देवताः स्वतन्त्राः, अचेतनाश्च तेषां पुरुषविधानाम् अधिष्ठातृत्वे भवन्ति। तत्कथम् इति सम्यक् अवगन्तुम् उदाहरणं दत्तं महर्षिणा यास्केन। यथा यज्ञो यजमानस्य इति। यद्यपि यज्ञस्य अधिष्ठातारः मन्त्रवर्णितदेवाः बहवः भवन्ति, यज्ञो वै विष्णुः अग्निः सर्वा देवताः इत्यादि श्रुतिवाक्येषु तद् अस्माभिः अवगन्तुं शक्यते, तथापि यज्ञकर्मणः अनुष्ठातृपुरुषाधीनत्वात् अनुष्ठीयमानत्वात् पुरुषेण तत्र यजमानस्य यज्ञः इति व्यवहारः। अमुक नाम कः यजमानः तस्य यज्ञः प्रवर्तते इति उच्यते। देवदत्तस्य अयं यज्ञः, यज्ञदत्तस्य अयं यज्ञः इति व्यवहारः वर्तते।
तद्वत् मन्त्राणामपि देवतानाम् आकृतिविषयेऽपि बोध्यम् इति वदति। व्यवहारदशायां यजमानस्य यज्ञः इति यथा व्यवहारः तद्वत् इदमपि बोध्यम्। अतः एष चाख्यानसमयः अर्थात् समयो नाम सिद्धान्तः इत्यर्थः। महाभारतादौ एष एव सिद्धान्तः प्रतिपादितः इति। आहत्य इदानीं किं फलितं? देवतानाम् आकारविषये मतचतुष्टयम् उपस्थापितम्। के ते इति चेत् पुरुषविधाः स्युः इति एकं, पुरुषाकारकाः देवताः इति एकं मतम्, अपुरुषविधाः स्युः अपुरुषाकारकाः देवताः इति द्वितीयम्, उभयविधाः अपि स्युः इति प्रामाण्यात् उभयविधे मंत्रलिंगे प्रामाण्य सद्भावात् उभयविधाः इति तृतीयं मतं, ततश्च कर्मात्मानः नित्यम् उभयविधम् इति मतचतुष्टयम् उपन्यस्तम्। तृतीये पक्षे उभयविधाः अपि देवताः स्वतन्त्राः इति, तथा च चतुर्थपक्षे पुरुषविधानां देवतानां प्रयोजनाय अपुरुषविधाः भवन्ति, अतः पुरुषविधानां तेषाम् अधिष्ठातृत्वे अपुरुषविधाः भवन्ति इति च अत्र भेदः अवगन्तव्यः। अतः अत्र एतत् सर्वं कथं सङ्गच्छति इति चेत् अत्र अस्माभिः बोध्यं कथं देवतानां महाभाग्यात् सर्वमिदम् उपपद्यते इति सिद्धान्तः। देवतानां महाभाग्यात् नाम परमैश्वर्ययुक्तत्वात् महाशक्तिसम्पन्नत्वात् एतत् सर्वम् उपपद्यते इति संक्षेपेण देवतानाम् आकारविषयकचर्चा अत्र समाप्यते। विशेषार्थावगमनाय भवद्भिः निरुक्तस्य सप्तमाध्यायस्य सम्पूर्णरूपेण अध्ययनं कर्तव्यम्। अत्र एतावन्मात्रं भवतु। अस्तु, धन्यवादः।